सर्वोपचारान् समर्पयामि पादुकेषु वैनतेयमावाहयामि सर्वोपचारान् समर्पयामि आवाहितेभ्यो सर्वेभ्यो देवताभ्यो नमः ध्यायामि आवाहयामि आसनं परिकल्पयामि हस्तयोरर्घ्यं समर्पयामि पादयोपाद्यं समर्पयामि मुखे आचमनीयं समर्पयामि औपचारिकस्नानं समर्पयामि स्नानानन्तरे आचमनीयं समर्पयामि वस्त्रयुग्मं समर्पयामि ऊर्ध्वपुण्ड्रान् परिकल्पयामि यज्ञोपवेदं समर्पयामि श्रीचन्दनं समर्पयामि पुष्पाणि समर्पयामि सर्वोपरि केशवाय नमः ॐ नारायणाय नमः माधवाय नमः नानाविध परिमल पत्र पुष्पाक्षतैः पूजयामि धूमोग्राय नमः ॐ मूर्धानन्दिवो अरतिं पृथिव्या वै स्वानमृताय जातमग्नं कविगुं सम्राज्यमतितो जनानामासन् मुद्रा प्रदर्शयामृते मध्ये मध्ये पानीं समर्पयामि हस्तप्रक्षालनं समर्पयामि समर्पयामि आचमनीयं समर्पयामि ताम्बूलं समर्पयामि ताम्बूलचर्वणानन्तरं मुखे आचमनीयं समर्पयामि पूर्णनीराजं दर्शयामि मङ्गलं कौसलेन्द्राय महनीय गुणात्मने चक्रवर्तितनूजाय सार्वभौमाय मङ्गलम् पूर्वयाचार्ये सत्कृताय अस्तु मङ्गलम् जय इंदिरारमण गोविन्द गोविन्द ॐ नारायणाय विद्महे वासुदेवाय धीमहि सुवर्ण दिव्य मंत्र पुष्पं समर्पयामि सर्वोपचारार्थे अक्षतान् समर्पयामि कृतेन आराधनेन भगवान् सर्वात्मकः सर्वं श्री आवाहितेभ्यो सर्वेभ्यो देवताभ्यो नमः सुप्रीतः सुप्रसन्नो वरदो भवतु चक्षतोदकं विसृजेतु सुरक्षं कुर्यात् गोविन्द स्वस्तिर्मानुषेभ्यः ऊर्ध्वं दिगातु भेषजं शन्नो अस्तु द्विपदे चतुष्पदे ॐ शान्ति शान्ति शान्तिः ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् भूमिं विश्वतो भूत्वा अत्यधिष्ठद्दशाङ्गुणौ पुरुष एवेदकं सर्वं यद्भूतं यद्यभूयो मृतत्वश्चेशानः यदन्नेनाधिरोहति एतावानस्य महिना अतोऽध्यायागुष्ठपूरुषः आलोस्य विश्वभूतानि त्रिपादश्चामृतं दिवे पादोद्भवतः पुरुषः पादोऽस्येह भवात् पुनः विष्णन्द्यक्रामतु शासनासने अभि विराजजायत विराजो अधिपुरुषः जातो अत्यरिच्यत पश्चाद्भूमिमघोरः पुरुषेण हविषा देवायज्ञमतन्वद सन्तो अस्यासीराज्यम् ग्रीष्म इद्मस्य रद्धविः ताश्चासन् परिधयः सप्तसमिधः कृताः देवायज्ञन्तन्वानाः अवध्वन्पुरुषं वसून् यज्ञं बर्हिः प्रोक्षन्ना पुरुषं जातमग्रदः तेन देवा अयजन्त साध्यारशयश्च ये तस्माज्जज्ञात् सर्वहु
संहृतं मृषदाज्ञो गुस्तागुश्चक्रे वायव्यानो आरण्यान् ग्राम्याश्च ये तस्मात्